सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। पुरातनकाले अशोकः कलिङ्गराज्यं पालयति स्म। एकदा सः मन्त्रिणा सह विहारार्थं गतवान्। मार्गे कश्चन बौद्धगुरुः दृष्टः। तदा अशोकः समीपं गत्वा भक्त्या तस्य पादयोः स्वस्य शिरः स्थापयित्वा नमस्कारं कृतवान्। अशोकस्य मन्त्रिणे एतत् न अरोचत। चक्रवर्ती अशोकः एवं नमस्कारं करोति इत्येतत् न शोभनम् इति तस्य विचारः। ततः तौ विहारं समाप्य प्रतिनिवृत्तौ। प्रासादं प्रति आगमनानन्तरं मन्त्री महाराजं पृष्टवान्, राजन्, भवान् किमर्थं तथा कृतवान् इति। महाराजः हसितवान्, परन्तु तस्य उत्तरं किमपि न उक्तवान्। कानिचन दिनानि अतीतानि। कदाचित् महाराजः मन्त्रिणम् आहूय उक्तवान्, मन्त्रिन्, अजस्य, व्याघ्रस्य, मनुष्यस्य च इति 3 शिरांसि आवश्यकानि मम। शीघ्रं तानि आनयतु इति। मन्त्री यद्यपि विस्मितः तथापि किमपि अनुक्त्वा मांसापणं गत्वा अजस्य शिरः क्रीतवान्। अरण्यं गत्वा मृगयया एकं व्याघ्रं हत्वा तस्य शिरः सङ्गृहीतवान्। ततश्च श्मशानं गत्वा तस्मिन् एव दिने मृतस्य कस्यचित् मनुष्यस्य शिरः कर्तयित्वा तदपि आनीतवान्। एवं च 3 अपि शिरांसि सङ्गृह्य तानि महाराजस्य समीपम् आनीतवान्। तानि दृष्ट्वा महाराजः उक्तवान्, समीचीनम्, इदानीं विपणिं गत्वा एतानि 3 अपि शिरांसि विक्रीय आगच्छतु इति। मन्त्री तानि गृहीत्वा विपणिं गतवान्। तत्र मांसभक्षकः कश्चन अजस्य शिरः क्रीतवान्। अन्यः कश्चन अलङ्कारप्रियः व्याघ्रस्य शिरः क्रीतवान्। स्वगृहद्वारे अलङ्काररूपेण तत् स्थापयामि इति तस्य विचारः आसीत्। परन्तु मनुष्यस्य शिरः न कोऽपि क्रीतवान्। निराशः मन्त्री राजभवनम् आगत्य महाराजं तदेव निवेदितवान्। भवतु, तत् कस्मैचित् दानरूपेण दत्त्वा आगच्छतु इति उक्तवान् महाराजः। मन्त्री पुनः विपणिं गत्वा प्रयत्नं कृतवान्। नगरस्य मुख्यमार्गेषु स्थित्वा अपि प्रयत्नं कृतवान्, परन्तु न कोऽपि जनः दानरूपेण अपि मनुष्यस्य शिरः स्वीकर्तुं सज्जः आसीत्। सायं पर्यन्तमपि प्रयत्नं कृत्वा निराशतया सः प्रत्यागतवान्। तं दृष्ट्वा महाराजः उक्तवान्, मन्त्रिन्, इदानीं ज्ञातं खलु, यावत् जीवामः तावदेव मनुष्यस्य मूल्यम्। जीवाभावे मनुष्यशरीरं व्यर्थम् एव। शिरः अपि तदा वराटिकामूल्यमपि न अर्हति। अतः एव यावत् जीवामः तदा एव सत्पुरुषाणां महात्मनां च पादकमलयोः शिरः स्थापनेन जीवनस्य धन्यता प्राप्तव्या अस्माभिः इति। तस्य वचनं श्रुत्वा मन्त्री समाहितः अभवत्।